श्रीमन्नारायणीयं दशकं 54 कालीय विषबाधितानां गोपानाम् उज्जीवनं कालीयमर्दनं श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द त्वत्सेवोत्कसौबरिर्नाम पूर्वं कालिन्द्यन्तर्द्वादशाब्दं तपस्यन् मीनव्राते स्नेहवान् भोगलोले साक्ष्यं साक्षादैक्ष्यताग्रे कदाचित् त्वद्वाहं तं सक्षुदं तृक्षसूनुं मीनं कञ्चिज्जक्षतं लक्षयन् सख तप्तश्चित्ते शप्तवानत्र चेत्त्वं जन्तून् भोक्ता जीवितं चापि मोक्ता तस्मिन् काले कालियक्ष्वेलदर्पात् सर्पाराते कल्पितं भागमश्नन् तेन क्रोधात् त्वत्पदाम्बोजभाजा पक्षक्षिप्तस्तद्दुरापं पयोगात् घोरे तस्मिन् सूरजानीरवासे तीरे वृक्षार्विक्षताक्ष्वेलवेगात् पक्षिव्राताः पेतुरभ्रे पतन्तः कारुण्यार्द्रं त्वन्मनस्तेन जातम् काले तस्मिन्नेकदासीरपाणिं मुक्त्वा याते यामुनं काननान्तं त्वय्युद्दाम ग्रीष्मभीष्मोष्मतप्ता गोपाला व्यापिबन् क्ष्वेलतोयं नश्यज्जीवान् विच्युतान् क्ष्मातलेतान् विश्वान् पश्यन्नच्युतत्वं दयार्द्रः प्राप्योपान्तं जीवयामासि तद्राक् पीयूषाम्बो वर्षेभिः श्रीकटाक्षैः किं जातो हर्षवर्षातिरेकः सर्वाङ्गेष्वित्युत्थिता गोपसङ्गाः दृष्ट्वाग्रे त्वां त्वत्कृतं तद्विदन्तः त्वामालिङ्गन् दृष्टनाना प्रभावाः गावश्चैवं लब्धजीवाः क्षणेन स्फीतानन्दास्त्वां च दृष्ट्वा पुरस्तात् द्रागाववृः सर्वतो हर्षबाष्पं व्यामुञ्चन्त्यो मन्दमुद्यन्निनादाः रोमाञ्चोऽयं सर्वतो न शरीरे भूयस्यन्तः काचिदानन्दमूर्छा आश्चर्योऽयं क्ष्वेलवेगो मुकुन्देति उक्तो गोपैर्नन्दितो वन्दितो भूः एवं भक्तान् मुक्तजीवानपि त्वं मुग्धापाङ्गैरस्तरोगांस्तनोषि तादृग्भूतस्फीतकारुण्यभूमा रोगात्पाया वायुगेहादिनाथ। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।